श्रीमन्नारायणीयं दशकम् 81। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामाम् यातो भूय सह खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनागास्थितो अस्ति पुर्याम् शक्रप्रस्थम् पुरमपि विभो संविधायागतो भूः भद्राम् भद्राम् भवदवरजाम् कौरवेणार्थ्यमानाम् त्वद्वाचा तामहृतकुहना मस्करी शक्रसूनुः तत्र क्रुद्धम् बलमनुनयन् प्रत्यगास्तेन सार्धम् शक्रप्रस्थम् प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन्नपि च यमुना कूलदृष्टाम् गृहीत्वा ताम् काळिन्दीम् नगरमगमः खाण्डव प्रीणिताग्निः भ्रातृत्रस्ताम् प्रणयविवशाम् देवपैतृष्वसेयीम् राज्ञाम् मध्ये सपदि जहृषे मित्रविन्दामवन्तीम् सत्याम् गत्वा पुनरुदवहो नग्नजिन्नन्दनाम् ताम् बध्वा सप्तापि च वृषभवरान् सप्तमूर्तिर्निमेषात् भद्राम् नाम प्रददुरतथे देव सप्तर्तनाद्याः तत्सोदर्याम् वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरप्यकृतलवनम् तोयमात्राभिलक्ष्यम् लक्ष्यम् छित्त्वा शफरमवृथा लक्ष्मणाम् मद्रकन्याम् अष्टावेवम् तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वम् सुरपतिगिरा भवमधुश्चेष्टितानि स्मृतायातम् पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामा उपवनमिवारातिभवनम् बिभिन्दन् दुर्गाणि त्रुटितपृतना शोणितरसैः पुरम् तावत् प्राग्ज्योतिषमकृथा शोणितपुरम् मुरस्त्वाम् पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिराम् मंशु भवता चतुर्दन्तैर्दन्ता बलपतिभिरिन्धानसमरम् रथाङ्गेन छित्त्वा नरकमकरोस्तीर्ण नरकम् स्तुतो भूम्या राज्यम् सपदि भगदत्तेऽस्य तनये गजम् चैकम् दत्त्वा हृदिघैथनागानिजपुरीम् खलेनाबद्धानाम् स्वगतमनसाम् षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिम् च विपुलम् भौमापाहृतकुण्डलम् तददितेर्दातुम् प्रयातो दिवम् शक्राद्यैर्महितः समम् दयितया द्युस्त्रीषु दत्तह्रिया कृत्वा कल्पतरुम् वृषाभिपतितम् जित्वेन्द्रमभ्यागमः तत्तु श्रीमदघोष ईदृश इति व्याख्यातुमेवाकृताः कल्पद्रुम् सत्यभामा भवनभुवि सृजन् व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारम् विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्याम् नारदालोकितविविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दशदशतनयान् पाहि वातालयेश श्रीहरये नमः।